ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच, मदनुग्रहाय परमं गुह्याद्मध्यात्मसंहितं यत्त्वयोक्तौ वचस्तेन मोहोऽयौ विगतो मम भवाप्ययौ हि भूतानां श्रुतौ वस्तरशो मया तत्त्वः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। एवमेतद्यथता तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। मन्यसे यदि तत् सत्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच, पश्च मे पार्थरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्य ऋचान्वस्तून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चार्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्चात्य सचराचरं मम देहे गुडाकेश यच्चान्यद्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच, एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याभरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं अनन्तौ विश्वतो मुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भास्सदृशी सा स्यात् भासस्तस्य महात्मनः। तस्तैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यत्येव देवस्य शरीरे पाण्डवस्तदा। ततस्तविस्मयाविष्टः सुष्ठरो माधनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच, पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्मानमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च स दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपं नान्तन्न मध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि पश्यामित्यान् दुर्निरीक्षं समन्तां दीप्तानलाकदितिमप्रमेयं समक्षरं परमौ वेदितव्यं तमस्य विश्वस्य परं निधानं समव्ययशाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यानन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रां स्वतेजसा विश्वमिदं तपन्तं द्यावापृथिव्योरिदमन्तरं हि व्याप्तं तयैकेन दिशश्चरि सर्वाः विश्वाद्भुतं रूपमुग्रन्थवेदं लोकत्रयं प्रवदितं महात्मन्। अमेहि त्वां सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृणन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः सुवन्ति त्वं स्तुतिभिः पुष्कलाभिः। रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतश्चोष्मशपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वौ विस्मितास्तैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बाहुबाहूरुपादं बाहूदरं बाहूदंश्राकरालं
दृष्ट्वा लोकास्प्रवदितास्तथाहं नभस्तुसन्दीप्तमनेकवर्णं व्याप्तानन्दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रवतितान्तरात्मा धृतिन्विन्दां च विष्णो संस्थाकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि यशो न जाने न लभे च शर्मा प्रसीददेवेश जगन्निवासा अमी चित्वान् धृतराष्ट्रस्य पुत्राः सर्वे सहैवानलिपालसङ्घैः भीष्मो द्रोणसूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति संस्थाकराळानि भयानिकानि केचिद्विलग्ना दशनात्तरेषु सन्दृशन्ते चूर्णितैरक्तमाङ्गैः यथा नदीनां बहवोऽम्भुवेगाः समुद्रमेवाभिमुखाद्रवन्ति तथा तवामी नरलोकवीराः विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः नैरीह्यसे ग्रसमानः समन्तात् लोकाः समस्ता गान्वत् नतर्वजलद्भिः तेजोभिरापूर्यजगत्समग्रम् वासन्तवोग्रास्ततपन्ति विष्णो आख्याहि मेको भववानुग्ररूपः नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत्ववृद्धः लोकान् समाहर्तुमिह प्रवृत्तः तुतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात्तमुत्तिष्ठ यशो लभस्वा जित्वा शत्रून्मुञ्च्वराज्यं समुद्रम् ये मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हत्वास्त्वं च हि मा व्यतिष्ठाः इत्यस्वचेता शरणे सपत्नात् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्याः जगत्प्रहृष्यत्यनृत्यते ते च रक्षांसि भीतानि दिशो ब्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन नमरेन्महात्मान् गरीयसे ब्राह्मणोऽप्यादिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्परैयत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परन्निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततौ विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणशशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्ताततः पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽस्ति सर्वः सखेति मत्वा प्रभसय्यदुक्तं हे कृष्ण ए यादव हे सखेति अजानता महिमान् तदे तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासार्थमतस्तुतोऽपि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं रक्षायये त्वा महमप्रमेयम् पितासि लोकस्य चराचरस्य समस्य पूज्यस्य गुरोर्गरीयान् न त्वस्तमोऽस्तभ्यदक्ख कुतोऽन्यः लोकत्रये
प्रतिमा प्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादयेत्वा महनीशमीढ्यं पितेव पुत्रश्च सखेव सख्युः प्रियः प्रियाया हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रवर्तितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवासा किरीटिनङ्गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुं महां तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भवविश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुवेदम् रूपं परं दर्शितमात्मयोगात् तेजोमयौ विश्वमनन्तमात्यं यन्मे त्वदन्येन न दृष्टपूर्वम् नैवेदयज्ञाद्यनैर्नदानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपशक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु ब्रवीरा मा ते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमुद्मेदं जपेतभिः प्रीतमानः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनौ वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुरात् वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं समसौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदर्दशमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहौ वेदैर्न तपसा न दानेन न चेच्यया शक्य एवंविधो द्रष्टुं दृष्टवानसि मा यथा भक्त्या तन्मन्यया सख्यः अहमेवं विधो अर्जुना ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तपा मत्कर्मकृन्मत्परमा मत्कर्मकृन्मत्परमः यद्भक्तसङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डवा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाः योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अहं त्वा सर्वपापेभ्यः मोक्ष इष्यामि मा शुचः श्रीकृष्णार्पणमस्तु।